ब्रह्मपुराणम् द्व्यधिकद्विशततमोऽध्यायः नरकवध वर्णनम् व्यास उवाच द्वारवत्याम् ततः शौरिम् शक्रस्त्रिभुवनेश्वरः आजगामाथ मुनयो मत्तैरावत पृष्ठगः प्रविश्य द्वारकां सोत समीपे च हरेस्तदा कथयामास दैत्यस्य नरकस्य विचेष्टितम्। इन्द्र उवाच त्वया नाथेन देवानां मनुष्यत्वेऽपि तिष्ठता प्रशमं सर्वदुःखाणि नीतानि मधुसूदन तपस्वी जनरक्षायै सोरिष्टो धेनुकस्तथा प्रलम्बात् यास्तथा केशी ते सर्वे निहतस्त्वया कंसकुवलया पीडः पूतना बालघातिनी नाशं नीतास्त्वया सर्वे येन्ये जगदुप्रद्रवाः नाशं नीतास्त्वया सर्वे येन्ये जगत् उपद्रवाः युष्मद्दोर्दण्डसम्बुद्धि परित्राते जगत्त्रये यज्ञे यज्ञः विप्राश्य तृप्तिं यान्ति दिवौकसः सोऽहं साम्प्रतमायातो यन्निमित्तं जनार्दन तच्छ्रुत्वा तत्प्रतीकार प्रयत्नं कर्तुमर्हसि। भौमोऽयं नरको नाम प्राग्ज्योतिषपुरेश्वरः करोति सर्वभूतानाम् अपघातमरिन्दम देवसिद्धसुरादीनां नृपाणां च जनार्दन हत्वा तु सुरकन्या रुरोध निजमन्दिरे चत्रं यत्सलिलस्रावी तज्जहार प्रचेतसः मन्दरस्य तथा शृङ्गं हृतवान्मणिपर्वतम् अमृतस्राविनी दिव्ये मातुर्मे मृतकुण्डले जहार सोऽसुरोदित्या वाञ्छत्यैरावतं द्वीपम् दुर्णीतमेतद्गोविन्द मया तस्य तवोदितम् यदत्र प्रतिकर्तव्यं तत्स्वयं परिमृश्यताम्। व्यास उवाच एते श्रुत्वा स्मितं कृत्वा भगवान् देवकी सुतः गृहीत्वा वासवं हस्ते समुत्तस्थो वरासनात् सञ्चिन्तितमुपारुह्य गरुडं गगनेचरम् सत्यभामां समारोप्य ययो प्राग्ज्योतिषं पुरम् आरुह्यैरावतं नागं शुक्रोऽपि त्रिदशालयम् ततो जगामसुमनाः पश्यतां द्वारकौकसाम् प्राग्ज्योतिषपुरस्यास्य समन्ताच्छत योजनम् आचितं भैरवै पाशैः परसैन्यनिवारणे तांश्चिच्छेद हरिपाशान् क्षिप्त्वा चक्रं सुदर्शनम् ततो मुरःसमुत्तस्थो तं जघान च केशवः मुरोस्तु तनयान् सप्तसहस्रास्तंस्ततो हरिः चक्रधाराग्नि निर्दग्धांश्चकार शलभाणिव
हत्वा मुरम हयग्रीवम तथा पंच जनम द्विजाः प्राग्ज्योतिष पुरम धीमांस्त्वमरावान् समुपद्रवत् प्राग्ज्योतिषपुरं धीमांस्त्वरावान् समुपद्रवत् नरके नास्य तत्राभोन्महासैन्येन संयुगः कृष्णस्य यत्र गोविन्दो जज्ञे दैत्यान् सहस्रशः शस्त्रास्त्रवर्षं मुञ्चन्तं सभौमं नरकं बलिम् क्षिप्त्वा चक्रं द्विधा चक्रे चक्री दैत्येय चक्रः हते तो नरके भूमेर्गृहीत्वा दिते कुण्डले उपतस्ते जगन्नाथं वाक्यं चेदमथाब्रवीत् धरण्युवाच यदाह मुद्रुता नाथ त्वया शुकर मूर्तिना त्वत्सम्पर्श भव पुत्र तदायं मय्य जायत सोऽयं त्वयैव दत्तो मे त्वयैव विनिपातितः गृहाण कुण्डले च मे पालयास्य च सन्ततिम् भारावतरणार्थाय ममैव भगवानिमम् अंशेन लोकमायातः प्रसाद सुमुख प्रभो त्वं कर्ता च विकर्ता च संहर्ता प्रभवो व्ययः जगत्स्वरूपो यश्च त्वं स्तूयसे च्युत किं मया व्यापी व्याप्य क्रियाकर्ता कार्यं च भगवान् सदा सर्वभूतात्म भूतात्मा स्तूयसे च्युत किं मया परमात्मा त्वमात्मा च भूतात्मा चाव्ययो भवान् यदा तदा स्तुतिर्नास्ति किमर्थं ते प्रवर्तताम् प्रसीद सर्वभूतात्मन् नरकेन कृतं च यत् तत् क्षम्यताम् अदोषाय मत्सुतस्य निपातितः व्यास उवाच तथेति चोक्त्वा धरणीं भगवान् भूतभावनः रत्नानि नरकवासा जग्राह मुनिसत्तमाः कन्यापुरे स कन्यानां षोडशातुलविक्रमः शताधिकानि ददृशे सहस्राणि द्विजोत्तमाः चतुर्दंष्ट्रान् गजांश्चोग्रान् षट्सहस्राणि दृष्टवान् काम्बोजानां तथाश्वानां नियुतान् एकविंशतिम् कन्यास्ताश्च तथा नागांस्तानश्वान् द्वारकां पुरीं प्रापयामास गोविन्दः सद्यो नरक किङ्करैः ददृशे वारुणं छत्रं तथैव मणिपर्वतम् आरोपयामास हरेर्गरुडे पतगेश्वरे आरुह्य च स्वयं कृष्णः सत्यभामा सहायवान् आदित्या कुण्डले दातुं जगामत्रिदशालयम् आदित्या कुण्डले दातुं जगामत्रिदशालयम् इति श्रीब्राह्मे महापुराणे द्व्यधिकद्विशततमोऽध्यायः